ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिरहर्तिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 14 पाठः गतपाठः प्रवृत्तः। अस्मिन् 14 पाठे अस्माभिः सर्वादौ तावत् शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे इति सूत्रस्य शब्दादीन् प्रातिपदिकानि शब्दादीनि प्रातिपदिकानि यानि सन्ति तानि आदाय उदाहरणानि उक्तानि। तत्र शब्दं करोति शब्दायते, वैरं करोति वैरायते, कलहं करोति कलहायते, अभ्रं करोति अभ्रायते, कण्वं करोति कण्वायते, मेघं करोति मेघायते इत्येतेषु अर्थेषु सर्वेषु लकारेषु तत्र रूपाणि उक्तानि। ततः पक्षे तत्करोति चष्टेति णिजपीष्यतेति न्यासः, अतः शब्दयति इत्यादीनि अपि रूपाणि भवन्ति इति तत्रोक्तम्। तथा चेत् वैरयति इत्यपि स्यात्, कलहयति, अभ्रयति, कण्वयति, मेघयति, परन्तु एतद् न्यासकारमते। अस्माभिः तु शब्दयति इति मूले एकमेव रूपं दत्तम्, अतः तानि एव रूपाणि अत्र उक्तानि। ततः सुदिनदुर्दिननीहारेभ्यश्च इति वार्तिकम् अस्माभिः पठितम्। अत्र सुदिनायते, दुर्दिनायते, नीहारायते इत्यादीनि रूपाणि पठितानि। तदनन्तरं तत्र सूत्रं पठितं सुखादिभ्यः कर्तृवेदनायाम् इति। सूत्रस्य अर्थः सुखादयः ये वर्तन्ते, नाम अस्मिन् गणे ये शब्दाः वर्तन्ते तेभ्यः कर्मभ्यः, ते कर्मभूताः यदा भवन्ति वेदनायाम् अर्थे क्यं स्यात्, वेदना कर्तुरेव चेत् सुखादीनि स्युः, वेदनायाः कर्ता यः वर्तते तस्य एव यदि सुखादीनि भवेयुः इति। वेदना नाम तत्र ज्ञानम् इति विदज्ञानधातोः सिद्ध्यति इदम्। अतः तत्र उक्तं सुखं वेदयते सुखायते उदाहरणम्। ततः उक्तं कर्तृग्रहणं किं, परस्य सुखं वेदयते। अत्र तु स्वस्य सुखं न जानाति, अन्यस्य कस्यचित् जानाति इति कृत्वा प्रत्ययः न भवति, नाम क्यङत्र न भवति इति। तदनन्तरं नमो वरिवश्चित्रङः क्यच् इति सूत्रम् अस्माभिः पठितुम् आरब्धम्। अस्मिन् सूत्रे किम् अनुवर्तते, पदविभागः इत्यादिकं सर्वमपि अस्माभिः गते पाठे कृतम्। अस्य सूत्रस्य अर्थः अग्रे द्रष्टव्यः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। नमो वरिवस्, नमस् वरिवस् चित्रं येषां समाहारद्वन्द्वात् पञ्चमी। आत्मने पदार्थं चित्रशब्दो ङिन्निर्दिष्टः। शब्दवैर इत्यतः करणे इत्यनुवर्तते। करणं क्रिया, सा च पूजा परिचर्याश्चर्यात्मिका विवक्षिता। नमसः पूजायां वरिवसः परिचर्यायां चित्रङ आश्चर्ये इति वार्तिकैः तदाह। एतावत् पर्यन्तः व्याख्याभागश्च अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे 14 पाठः नामधातुप्रकरणस्य प्रवृत्तोऽभूत्। अधुना तावत् नामधातुप्रकरणस्यास्य अस्माकं क्रमे 15 पाठः आरब्धो भवति। तत्र व्याख्यातारमनुसरन्तः अग्रे गच्छामः। कथयति करणे इत्यनुवृत्तेरित्यादिना। मूले पश्यन्तु, करणे इत्यनुवृत्तेः
क्रियाविशेषे करणे कुतः अनुवर्तते शब्दवैरकलः प्रकरणमेकेभ्यः करणे इति। क्रियाविशेषे पूजायां परिचर्यायाम् आश्चर्ये च इति, नाम एते सर्वेपि अर्थाः तत्र भाष्ये पठितानां वार्तिकानां कारणात् लभ्यन्ते। व्याख्यात्रा ते उक्ताः एव नमसः पूजायां, नाम सूत्रे विद्यमाने नमस् विद्यमानात् नमस् इति शब्दात् प्रकृते क्यं यः अस्ति सः पूजार्थे भवतु इति। एवं खलु, यतः एतत् प्रकृतसूत्रं प्रति क्यङः अपि अनुवर्तनं ज्ञेयं खलु। नैव क्षन्तव्यः, क्यङ न, प्रत्ययस्तु सूत्रे एव अस्ति, क्षन्तव्यः, प्रमादः, क्यच्, एवं खलु। अपि च द्वितीयशब्दः कः अस्ति, वरिवस् एतस्मात् क्यच चेत् परिचर्यायां, वरिवसः परिचर्यायाम् इति वार्तिकद्वारा अर्थनिर्णयः क्रियते। चित्रम् इति एतस्मात् क्यच चेत् आश्चर्ये अर्थे एव भवति। अतः एवं सूत्रार्थः लभ्यते। किं क्रियाविशेषेण करणे इत्यनुवृत्तेः क्रियाविशेषः तत्र गम्यमानः स्यात्, क्रिया काचित् जायमाना स्यात्। क्रियाविशेषे पूजायां परिचर्यायाम् आश्चर्ये च, तदनुपदमेव उदाहरणैः स्फुटीकरिष्यते। कथयति, नमस्यति देवान् इति नमस् इत्यस्मात् क्यचि परतः उदाह्रियते। नमस्यति देवान् इति पूजयति इत्यर्थः इति अस्ति मूले। यतः नमसः पूजायाम् इत्युक्तं खलु। कथयति, कारकविभक्तेर्वलीयस्त्वात् द्वितीया क्व देवान् इत्यत्र परिभाषा पठिता खलु पूर्वं कारकेषु। उपपदविभक्तेः कारकविभक्तिर्वलीयसी इति। एवं खलु। तर्हि तद् नः क्येति नियमात् प्रकृते नमस् इत्येतस्य पदत्वं न भवति इति कृत्वा सस्य ऋत्वमपि न भवति, सकारः तथैव तिष्ठति। एवं खलु। अस्तु, अत्र आदौ रूपाणि वदामः। नमस्यति, नमस्यतः, नमस्यन्ति, नमस्यसि, नमस्यत्थः, नमस्यथ, नमस्यामि, नमस्यावः, नमस्यामः। एवं खलु। पूजयति इति तत्र अर्थो भवति। अस्तु, लिटि, तत्रापि क्रीं लिटि क्यच् अस्ति खलु। अतः तत्र आत्मनेपदनिमित्तं किमपि नास्ति इति कृत्वा परस्मैपदविधानमेव क्यजन्ता तत्र भविष्यति इति अपि अवधेयम्। एवं खलु। चित्रणः विषये तु तथा नास्ति, तद् अनुपदमेव स्फुटी भविष्यति। अस्तु, लिटि, क्रीं लिटि, नमस्याञ्चकार, नमस्याञ्चक्रतुः, नमस्याञ्चक्रुः, नमस्याञ्चकर्थ, नमस्याञ्चक्रतुः, नमस्याञ्चक्र, नमस्याञ्चकार, नमस्याञ्चकर, नमस्याञ्चकृव, नमस्याञ्चकृम, भुविलिटि। नमस्यां बभूव, नमस्यां बभूवतुः, नमस्यां बभूवुः, नमस्यां बभूविथ, नमस्यां बभूवथुः, नमस्यां बभूव, नमस्यां बभूव, नमस्यां बभूविव, नमस्यां बभूविम, असिलिटि। नमस्यामास, नमस्यामासतुः, नमस्यामासुः, नमस्यामासिथ, नमस्यामासतुः, नमस्यामास, नमस्यामास, नमस्यामासिव, नमस्यामासिम, लुटि। नमस्यिता, नमस्यितारो, नमस्यितारः, नमस्यितासि, नमस्यितास्थः, नमस्यितास्थ, नमस्यितास्मि, नमस्यितास्वः, नमस्यितास्मः, लृटि। नमस्यिष्यति, नमस्यिष्यतः, नमस्यिष्यन्ति, नमस्यिष्यसि, नमस्यिष्यथः, नमस्यिष्यथ, नमस्यिष्यामि, नमस्यिष्यावः, नमस्यिष्यामः, लोटि। नमस्यतु, नमस्यतात्, नमस्यतां, नमस्यन्तु, नमस्य, नमस्यतात्, नमस्यतं, नमस्यत, नमस्यानि, नमस्याव, नमस्याम, लङि। अनमस्यत्, अनमस्यताम्, अनमस्यन्, अनमस्यः, अनमस्यतम्, अनमस्यत, अनमस्यम्, अनमस्याव, अनमस्याम, विधिलिङि। नमस्येत्, नमस्येतां, नमस्येयुः, नमस्येः, नमस्येतं, नमस्येत, नमस्येयं, नमस्येव, नमस्येयं, नमस्येम।
आशीर्लिङ्गि नमस्यात् नमस्यास्तां नमस्यासुः नमस्याः नमस्यास्तं नमस्यास्ता नमस्यासं नमस्यास्व नमस्यास्म लुङि अनमस्यीत् अनमस्यिष्टाम् अनमस्यिषुः अनमस्यीः अनमस्यिष्टम् अनमस्यिष्टा अनमस्यिषम् अनमस्यिष्याव अनमस्यिष्व अनमस्यिष्म लृङि अनमस्यिषत् अनमस्यिष्यताम् अनमस्यिष्यन् अनमस्यिषः अनमस्यिष्यतम् अनमस्यिष्यता अनमस्यिष्यम् अनमस्यिष्याव अनमस्यिष्याम इति अत्र रूपाणि भवन्ति। अधुना अग्रिमं शब्दमादाय पश्यामः। व्याख्याता कथयति परिचर्या शुश्रूषा इति मत्वा आह शुश्रूषते इत्यर्थे इति। मूले वरिवस्यति गुरुं शुश्रूषते इति अर्थो भवति। अस्तु अत्र रूपाणि वदामः। वरिवस्य इति क्यजन्तः नामधातुः भवति। अस्य लटि वरिवस्यति वरिवस्यतः वरिवस्यन्ति वरिवस्यसि वरिवस्यत्थः वरिवस्यथ वरिवस्यामि वरिवस्यावः वरिवस्यामः। लिटि क्रीलिटि वरिवस्याञ्चकार वरिवस्याञ्चक्रतुः वरिवस्याञ्चक्रुः वरिवस्याञ्चकर्थ वरिवस्याञ्चक्रतुः वरिवस्याञ्चक्र वरिवस्याञ्चकार वरिवस्याञ्चक्र वरिवस्याञ्चकृः वरिवस्याञ्चकृम। भुविलिटि वरिवस्यां बभूव वरिवस्यां बभूवतुः वरिवस्यां बभूवुः वरिवस्यां बभूविध वरिवस्यां बभूवथुः वरिवस्यां बभूव वरिवस्यां बभूव वरिवस्यां बभूविव वरिवस्यां बभूविम। असिलिटि वरिवस्यामास वरिवस्यामासतुः वरिवस्यामासुः वरिवस्यामासिथ वरिवस्यामासतुः वरिवस्यामास वरिवस्यामास वरिवस्यामासिव वरिवस्यामासिम। लुडि वरिवस्यिता वरिवस्यितारो वरिवस्यितारः वरिवस्यितासि वरिवस्यितास्थः वरिवस्यितास्था वरिवस्यितास्मि वरिवस्यितास्वः वरिवस्यितास्मः। लृटि वरिवस्यिष्यति वरिवस्यिष्यतः वरिवस्यिष्यन्ति वरिवस्यिष्यसि वरिवस्यिष्यथः वरिवस्यिष्यथः वरिवस्यिष्यामि वरिवस्यिष्यावः वरिवस्यिष्यामः। लोटि वरिवस्यतु वरिवस्यतात् वरिवस्यतां वरिवस्यन्तु वरिवस्य वरिवस्यतात् वरिवस्यतं वरिवस्यत वरिवस्यानि वरिवस्याव वरिवस्याम। लृङि अवरिवस्यत् अवरिवस्यताम् अवरिवस्यन् अवरिवस्यः अवरिवस्यतम् अवरिवस्यत अवरिवस्यम् अवरिवस्याव अवरिवस्याम। विधिलिङि वरिवस्येत् वरिवस्येतां वरिवस्येयुः वरिवस्येः वरिवस्येतं वरिवस्येत वरिवस्येयं वरिवस्येव वरिवस्येम। आशीर्लिङि वरिवस्यात् वरिवस्यास्तां वरिवस्यासुः वरिवस्याः वरिवस्यास्तं वरिवस्यास्त वरिवस्यासं वरिवस्यास्व वरिवस्यास्म। लुङि अवरिवस्यीत् अवरिवस्यिष्टाम् अवरिवस्यिषुः अवरिवस्यीः अवरिवस्यिष्टम् अवरिवस्यिष्टा अवरिवस्यिषम् अवरिवस्यिष्व अवरिवस्यिष्म। लृङि अवरिवस्यिष्यत् अवरिवस्यिष्यताम् अवरिवस्यिष्यन् अवरिवस्यिष्यः अवरिवस्यिष्यतम् अवरिवस्यिष्यत अवरिवस्यिष्यम् अवरिवस्यिष्याव अवरिवस्यिष्याम इति इमानि रूपाणि भवन्ति। अग्रे कथयति आश्चर्यशब्दः विस्मयवाची इति मत्वा विस्मयते इत्यर्थः। मूले चित्रीयते विस्मयते इत्यर्थः विस्मापयते इत्यन्ये। व्याख्याता कथयति आश्चर्यशब्दः विस्मापनपरः इति भावः ततश्चित्रीयमाणो असौ इति भट्टिः कथयति। अग्रे कथयति असौ मायामृगो विस्मयम् उत्पादयन् इत्यर्थः। मूले उदाहृतं करोमि चित्रीयते विस्मयते इत्यर्थः विस्मापयते इति नाम अर्थमेव स्वीकृत्य प्रतिपादयन्ति केचन अन्ये अपि अत्र। एवम् अर्थस्वीकारे अत्र भेदः दृश्यते। अस्तु प्रकृते चित्रीय इति भवति खलु। तर्हि क्यचि परतः क्यचि चैतन्येन
ईत्वं भवति। ङिन्निपातनकारणात् क्यजन्तः सन्नपि अयं धातुः नाम चित्रमिति प्रकृतेः ङिन्निपातनकारणात् क्यचि निमित्तानि न सन्ति चेदपि क्यजन्तादपि आत्मनेपदमेव अत्र भवति। एवं खलु। अन्यथा ङित्करणं व्यर्थं स्यात्। रूपाणि वदामः। चित्रीयते, चित्रीयेते, चित्रीयन्ते, चित्रीयसे, चित्रीयेते, चित्रीयध्वे, चित्रीये, चित्रीयावहे, चित्रीयामहे। लिटि तत्रापि क्रीलिटि। चित्रीयाञ्चक्रे, चित्रीयाञ्चक्राते, चित्रीयाञ्चक्रिरे, चित्रीयाञ्चकृषे, चित्रीयाञ्चक्राथे, चित्रीयाञ्चकृड्वे, चित्रीयाञ्चक्रे, चित्रीयाञ्चकृवहे, चित्रीयाञ्चकृमहे। ततः भुविलिटि। चित्रीयां बभूव, चित्रीयां बभूवतुः, चित्रीयां बभूवुः, चित्रीयां बभूविध, चित्रीयां बभूवथुः, चित्रीयां बभूव, चित्रीयां बभूव, चित्रीयां बभूविव, चित्रीयां बभूविम। असिलिटि। चित्रीयामास, चित्रीयामासतुः, चित्रीयामासुः, चित्रीयामासिथ, चित्रीयामासथुः, चित्रीयामास, चित्रीयामास, चित्रीयामासिव, चित्रीयामासिम। लुटि। चित्रीयिता, चित्रीयितारौ, चित्रीयितारः, चित्रीयितासे, चित्रीयितासाथे, चित्रीयिताध्वे, चित्रीयिताहे, चित्रीयितास्वहे, चित्रीयितास्महे। लृटि। चित्रीयिष्यते, चित्रीयिष्येते, चित्रीयिष्यन्ते, चित्रीयिष्यसे, चित्रीयिष्येथे, चित्रीयिष्यध्वे, चित्रीयिष्ये, चित्रीयिष्यावहे, चित्रीयिष्यामहे। लुटि। चित्रीयतां, चित्रीयेतां, चित्रीयन्तां, चित्रीयस्व, चित्रीयेथां, चित्रीयध्वं, चित्रीयै, चित्रीयावहै, चित्रीयामहै। अचित्रीयत, अचित्रीयेताम्, अचित्रीयन्त, अचित्रीयथाः, अचित्रीयेथाम्, अचित्रीयध्वम्, अचित्रीये, अचित्रीयावहि, अचित्रीयामहि। विधिङि। चित्रीयेत, चित्रीयेयातां, चित्रीयेरन्, चित्रीयेथाः, चित्रीयेयाथां, चित्रीयेध्वं, चित्रीयेया, चित्रीयेवहि, चित्रीयेमहि। आशीर्लिङ्गि। चित्रीयिषीष्ट, चित्रीयिषीयास्तां, चित्रीयिषीरन्, चित्रीयिषीष्ठाः, चित्रीयिषीयास्तां, चित्रीयिषीढ्वं, चित्रीयिषीय, चित्रीयिषीवहि, चित्रीयिषीमहि। लुङि। अचित्रीयिष्ट, अचित्रीयिषाताम्, अचित्रीयिषत, अचित्रीयिष्ठाः, अचित्रीयिषाथाम्, अचित्रीयिढ्वम्, अचित्रीयिषि, अचित्रीयिष्वहि, अचित्रीयिष्महि। लृङि। अचित्रीयिष्यत, अचित्रीयिष्येताम्, अचित्रीयिष्यन्त, अचित्रीयिष्यथाः, अचित्रीयिष्येथाम्, अचित्रीयिष्यध्वम्, अचित्रीयिष्ये, अचित्रीयिष्यावहि, अचित्रीयिष्यामहि। इमानि अत्र रूपाणि भवन्ति। ततः इदानीम् अग्रिमं सूत्रं पठनीयं वर्तते। व्याख्याता इङ्गितं करोति। पुच्छभाण्ड मूले पुच्छभाण्डचीवराणिङ् इत्यस्ति। तत्र पुच्छञ्च भाण्डञ्च चीवरञ्च समाहारो भवति। तस्मात् पुच्छभाण्डचीवरात् नाम पुच्छभाण्डचीवरम् इति समाहारः भवति। तस्मात् पुच्छभाण्डचीवरात् णिङ् णिङ् इति प्रथमान्तं विधीयमानं भवति। समीचीनं। तर्हि नाम एतेभ्यः शब्देभ्यः णिङ् इति प्रत्ययो भवति इत्यर्थः। सम्यक्। परन्तु कस्मात् शब्दात् कस्मिन् अर्थे अयं न प्रकृते विद्यमानाः ये शब्दाः वर्तन्ते तेषु शब्देषु कस्मात् शब्दात् कस्मिन् अर्थे णिङ् प्रत्ययः अयं भवति इत्येतदर्थं वार्तिकानि अत्र कानिचन पठ्यन्ते। आदौ पुच्छादुदसने व्यसने पर्यसने च व्याख्याता कथयति इति वार्तिकं नाम एतद् वार्तिकम् अस्ति। एवं खलु। नाम पुच्छ इति शब्दात् पुच्छशब्दः प्रथमः शब्दः अस्ति खलु वार्तिके। पुच्छ इति शब्दात् व्यसने पर्यसने पुच्छादुदसने एवमेव पुच्छात्
उदसने एवम् उदसने व्यसने पर्यसने च अयम् अणिङ् भवति इति भावः। तत्र किं नाम उदसनम् एवं खलु। अस्य विषये मूले तु व्यसनविषये कथयन् अस्ति, पर्यसनविषये उदसनविषये च न कथयन् अस्ति। व्याख्याता विविधं विरुद्धं वा पुच्छम् उत्क्षिपति इत्यर्थः उत्पुच्छ्यते इत्यस्य। एवं खलु। वस्तुतः उदसन इति शब्दस्य सामान्यतया अर्थः स्पष्टः एव अस्ति इति कृत्वा न प्रदत्तः स्यात् मूले। उदोपसर्गपूर्वकात् असुक्षेपणे इति धातुः भवति खलु, नाम ऊर्ध्वं प्रति क्षेपणम् उदसनम् इति। तर्हि व्यसनं नाम तद् कथ्यते विविधं विरुद्धं वोत्क्षेपणं व्यसनं। विविधं नाम बहुप्रकारैः, अपि च विरुद्धं यदि केनापि क्षिप्तं तर्हि तस्य विरुद्धे क्षेपणं कस्यचित् वस्तुनः न पुच्छस्य एव। विविधं विरुद्धं वोत्क्षेपणं व्यसनं। पर्यसनं नाम तस्य सर्वतः चालनम् इव। व्याख्याता कथयति उत्पुच्छ्यते विविधं विरुद्धं वा पुच्छम् उत्क्षिपति इत्यर्थः। विरुद्धं वा विपरीतं वा सर्वतः वा अथवा उपरि वा ऊर्ध्वभागं प्रति वा स्वकीयं पुच्छम् उत्क्षिपति। शुनको वा गोधा वा सर्पो वा तद् प्रसङ्गानुसारं प्रयोगः कर्तुं शक्यते। उत्पुच्छ्यते अणिङ् अस्ति, तर्हि अणेः व्यवस्था स्मर्तव्या भवेत् अत्र। तर्हि विविधं विरुद्धं वा पुच्छम् उत्क्षिपति इति अर्थे प्रकृते तदेव उदुपसर्गपूर्वकात् पुच्छधातोः उदुपसर्गः अत्र ग्राह्यः एव। उदु उपसर्गपूर्व अथवा उद् इति पूर्वपदत्वात् पुच्छ इति शब्दात् पुच्छभाण्डजीवराण्यङ् इत्यनेन णिङ् प्रत्ययः भवति, तस्य इ अवशिष्यते। उत् पुच्छा इ। इदानीं प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च एतेन इष्टवद्भावः भवति अणेः। प्रातिपदिकात् अयम् अणिङ् विहितः वर्तते खलु, अणि विहितः वर्तते खलु। अतः टेः इत्यनेन उत्पुच्छ इत्यत्र विद्यमानस्य अकारस्य लोपः भवति। चकारोत्तरवर्तीयः अकारः, तस्य लोपः भवति। उत्पुच्छ इ उत्पुच्छि इति जायते। उत्पुच्छि इति ण्यन्तात् धातोः तत्र लटि तप्रत्यये शपि च उत्पुच्छ्यते एत्वादिकं कृत्वा उत्पुच्छ्यते इति लिटि रूपाणि भवति, इति लटि रूपं सिद्ध्यति। अस्य अन्यानि रूपाणि वदामः। उत्पुच्छ्यते उत्पुच्छ्येते उत्पुच्छन्ते उत्पुच्छ्यसे उत्पुच्छ्येथे उत्पुच्छध्वे उत्पुच्छ्ये उत्पुच्छावहे उत्पुच्छामहे। ततः लिटि तत्रापि क्रीं लिटि। उत्पुच्छ्याञ्चक्रे उत्पुच्छ्याञ्चक्राते उत्पुच्छ्याञ्चक्रिरे उत्पुच्छ्याञ्चकृषे उत्पुच्छ्याञ्चक्राथे उत्पुच्छ्याञ्चक्रिड्वे उत्पुच्छ्याञ्चक्रे उत्पुच्छ्याञ्चक्रिपहे उत्पुच्छ्याञ्चक्रिमहे। भुविलिटि। उत्पुच्छ्यां बभूव उत्पुच्छ्यां बभूवतुः उत्पुच्छ्यां बभूवुः उत्पुच्छ्यां बभूविथ उत्पुच्छ्यां बभूवथुः उत्पुच्छ्यां बभूव उत्पुच्छ्यां बभूव उत्पुच्छ्यां बभूविव उत्पुच्छ्यां बभूविम। असिलिटि। उत्पुच्छ्यामास उत्पुच्छ्यामासतुः उत्पुच्छ्यामासुः उत्पुच्छ्यामासिथ उत्पुच्छ्यामासथुः उत्पुच्छ्यामास उत्पुच्छ्यामास उत्पुच्छ्यामासिव उत्पुच्छ्यामासिम। लुटि। उत्पुच्छयिता उत्पुच्छयितारो उत्पुच्छयितारः उत्पुच्छयितास्ये उत्पुच्छयितासाथे उत्पुच्छयिताद्वे उत्पुच्छयिताहे उत्पुच्छयितास्वहे उत्पुच्छयितास्महे। ततः लृटि। उत्पुच्छिष्यते उत्पुच्छिष्येते उत्पुच्छिष्यन्ते
उत्पुच्छिष्यसे उत्पुच्छिष्येथे उत्पुच्छिष्यध्वे उत्पुच्छिष्ये उत्पुच्छिष्यावहे उत्पुच्छिष्यामहे। लोटी। उत्पुच्छताम् उत्पुच्छेताम् उत्पुच्छन्ताम् उत्पुच्छस्व उत्पुच्छेताम् उत्पुच्छध्वम् उत्पुच्छ्ये उत्पुच्छावहि उत्पुच्छामहि। नैव उत्पुच्छ्यै उत्पुच्छावहै उत्पुच्छामहि। लङि। उदापुच्छयता उदापुच्छयेताम् उदापुच्छयन्ता उदापुच्छयथाः उदापुच्छयेताम् उदापुच्छयध्वम् उदापुच्छये उदापुच्छयावहि उदापुच्छयामहि। विधिनी। उत्पुच्छयेता उत्पुच्छयेयाताम् उत्पुच्छयेरन् उत्पुच्छयेथाः उत्पुच्छयेयाताम् उत्पुच्छयेध्वम् उत्पुच्छयेय उत्पुच्छयेवहि उत्पुच्छयेमहि। आशीर्लिङ्गि। उत्पुच्छयीषीष्ट उत्पुच्छयीषीयास्ताम् उत्पुच्छयीषीरन् उत्पुच्छयीषीष्ठाः उत्पुच्छयीषीयास्ताम् उत्पुच्छयीषीध्वम् उत्पुच्छयीषीय उत्पुच्छयीषीवहि उत्पुच्छयीषीमहि। लुङिच्लेः च्यङि द्वित्वादिकं कृत्वा उदापुपुच्छता उदापुपुच्छता उदापुपुच्छेताम् उदापुपुच्छन्ता उदापुपुच्छथाः उदापुपुच्छेताम् उदापुपुच्छध्वम् उदापुपुच्छे उदापुपुच्छावहि उदापुपुच्छामहि। एवं रूपाणि अत्र अवगन्तव्यानि। समीचीनम्। एवमेव तत्र एतत्तु उदसनार्थे व्यसनार्थे वि उपसर्गः आगमिष्यति। तत्र विपुच्छ्यते इति भविष्यति। सम्यक्। तस्मिन् तद् मूलरूपं दत्तमेव अस्ति, अतः तस्मिन् पक्षे अपि रूपाणि वदामः। अस्तु। तत्र विपुच्छते विपुच्छ्येते विपुच्छन्ते विपुच्छसे विपुच्छ्येथे विपुच्छध्वे विपुच्छे विपुच्छावहे विपुच्छामहे। ततः लिटि। विपुच्छाञ्चक्रे विपुच्छाञ्चक्राते विपुच्छाञ्चक्रिरे विपुच्छाञ्चकृषे विपुच्छाञ्चक्राथे विपुच्छाञ्चकृड्वे विपुच्छाञ्चक्रे विपुच्छाञ्चक्रिवहे विपुच्छाञ्चक्रिमहे। ततः भुवि लिटि। विपुच्छां बभूव विपुच्छां बभूवतुः विपुच्छां बभूवुः विपुच्छां बभूविथ विपुच्छां बभूवथुः विपुच्छां बभूव विपुच्छां बभूव विपुच्छां बभूविव विपुच्छां बभूविम। ततः असि लिटि। विपुच्छामास विपुच्छामासतुः विपुच्छामासुः विपुच्छामासिथ विपुच्छामासतुः विपुच्छामास विपुच्छामास विपुच्छामासिव विपुच्छामासिम। तदनन्तरं लुटि। विपुच्छयिता विपुच्छयितारौ विपुच्छयितारः विपुच्छयितासि विपुच्छयितासे विपुच्छयितासाथे विपुच्छयिताध्वे विपुच्छयिताहे विपुच्छयितास्वहे विपुच्छयितास्महे। लृटि। विपुच्छयिष्यते विपुच्छयिष्येते विपुच्छयिष्यन्ते विपुच्छयिष्यसे विपुच्छयिष्येथे विपुच्छयिष्यध्वे विपुच्छयिष्ये विपुच्छयिष्यावहे विपुच्छयिष्यामहे। ततः लृटि। नैव। लोटि। विपुच्छयतां विपुच्छयेतां विपुच्छयन्तां विपुच्छयस्व विपुच्छयेतां विपुच्छयध्वम् विपुच्छयै विपुच्छयावहै विपुच्छयामहि। लङि। व्यपुच्छयता व्यपुच्छयतां व्यपुच्छयन्त। नैव। पुनः वदामि। व्यपुच्छयता व्यपुच्छयेतां व्यपुच्छयन्त व्यपुच्छयथाः व्यपुच्छयेतां व्यपुच्छयध्वम् व्यपुच्छये व्यपुच्छयावहि व्यपुच्छयामहि। विधिनी। विपुच्छयेता विपुच्छयेयातां विपुच्छयेरन् विपुच्छयेथाः विपुच्छयेयाथां विपुच्छयेध्वम् विपुच्छयेय विपुच्छयेवहि विपुच्छयेमहि। आशीर्लिङ्गि। विपुच्छयीषीष्ट विपुच्छयीषीयास्तां विपुच्छयीषीरन् विपुच्छयीषीष्ठाः विपुच्छयीषीयास्तां विपुच्छयीषीध्वम् विपुच्छयीषीय विपुच्छयीषीवहि विपुच्छयीषीमहि।
लुङि व्यपुपुच्छता व्यपुपुच्छता व्यपुपुच्छेतां व्यपुपुच्छन्ता व्यपुपुच्छथाः व्यपुपुच्छेतां व्यपुपुच्छध्वं व्यपुपुच्छे व्यपुपुच्छावहि व्यपुपुच्छामहि लृङि व्यपुच्छयिष्यता व्यपुच्छयिष्येतां व्यपुच्छयिष्यन्ता व्यपुच्छयिष्यथाः व्यपुच्छयिष्येतां व्यपुच्छयिष्यध्वं व्यपुच्छयिष्ये व्यपुच्छयिष्यावहि व्यपुच्छयिष्यामहि परि उदरौ पूर्वतयापि मूलरूपं दृश्यते परिपुच्छ्यते इदं प्रायः पर्यसनार्थे क्रमशः रूपं प्रदत्तं रूपाणि वदामः लटि परिपुच्छ्यते परिपुच्छ्येते परिपुच्छ्यन्ते एवं खलु परिपुच्छयसे परिपुच्छयेथे परिपुच्छयध्वे परिपुच्छये परिपुच्छयावहे परिपुच्छयामहे समीचीनं ततः लिटि तत्रापि क्रीलिटि परिपुच्छयाञ्चक्रे परिपुच्छयाञ्चक्राते परिपुच्छयाञ्चक्रिरे परिपुच्छयाञ्चकृषे परिपुच्छयाञ्चक्राथे परिपुच्छयाञ्चकृड्वे परिपुच्छयाञ्चक्रे परिपुच्छयाञ्चक्रिवहे परिपुच्छयाञ्चक्रिमहे भुवि लिटि परिपुच्छयां बभूव परिपुच्छयां बभूवतुः परिपुच्छयां बभूवुः परिपुच्छयां बभूविथ परिपुच्छयां बभूवत्थुः परिपुच्छयां बभूव परिपुच्छयां बभूव परिपुच्छयां बभूविव परिपुच्छयां बभूविम असिलिटि परिपुच्छयामास परिपुच्छयामासतुः परिपुच्छयामासुः परिपुच्छयामासिथ परिपुच्छयामासथुः परिपुच्छयामास परिपुच्छयामास परिपुच्छयामासिव परिपुच्छयामासिम लुटि परिपुच्छयिता परिपुच्छयितारौ परिपुच्छयितारः परिपुच्छयितासे परिपुच्छयितासाथे परिपुच्छयिताध्वे परिपुच्छयिताहे परिपुच्छयितास्वहे परिपुच्छयितास्महे लृटि परिपुच्छयिष्यते परिपुच्छयिष्येते परिपुच्छयिष्यन्ते परिपुच्छयिष्यसे परिपुच्छयिष्येथे परिपुच्छयिष्यध्वे परिपुच्छयिष्ये परिपुच्छयिष्यावहे परिपुच्छयिष्यामहे लोटि परिपुच्छयतां परिपुच्छयेतां परिपुच्छयन्तां परिपुच्छयस्व परिपुच्छयेथां परिपुच्छयध्वं परिपुच्छयै परिपुच्छयावहै परिपुच्छयामहै लङि पर्यपुच्छयता पर्यपुच्छयेतां पर्यपुच्छयन्ता पर्यपुच्छयेथाः पर्यपुच्छयथाः पर्यपुच्छयेथां पर्यपुच्छयध्वं पर्यपुच्छये पर्यपुच्छयावहि पर्यपुच्छयामहि विधिनेङि परिपुच्छयेत परिपुच्छयेयातां परिपुच्छयेरन् परिपुच्छयेथाः परिपुच्छयेयाथां परिपुच्छयेध्वं परिपुच्छयेय परिपुच्छयेवहि परिपुच्छयेमहि लुङि परिपुच्छयीषीष्ट परिपुच्छयीषीयास्तां परिपुच्छयीषीरन् परिपुच्छयीषीष्ठाः परिपुच्छयीषीयास्थां परिपुच्छयीषीध्वं परिपुच्छयीषीय परिपुच्छयीषीवहि परिपुच्छयीषीमहि इति आशीर्लिङि लुङि पर्यपुपुच्छत् पर्यपुपुच्छेतां पर्यपुपुच्छन्त पर्यपुपुच्छथाः पर्यपुपुच्छेतां पर्यपुपुच्छध्वं पर्यपुपुच्छेय पर्यपुपुच्छे पर्यपुपुच्छे पर्यपुपुच्छावहि पर्यपुपुच्छामहि एवं खलु ततः लृङ्लकारः पर्यपुच्छयिष्यत पर्यपुच्छयिष्येतां पर्यपुच्छयिष्यन्त पर्यपुच्छयिष्यथाः पर्यपुच्छयिष्येथां पर्यपुच्छयिष्यध्वं पर्यपुच्छयिष्ये पर्यपुच्छयिष्यावहि पर्यपुच्छयिष्यामहि एवं रूपाणि अत्र भवन्ति ततः अग्रिमम् अधुना गणसूत्रमत्र नैव वार्तिकमत्र पठामः यतोहि अग्रिमशब्दः भवति तत्र भाण्डशब्दः भाण्डशब्दात् विशिष्टे अर्थे णिङ् भवति भाण्डात् समाचयने इत्युच्यते
कथयति व्याख्याता इत्यपि वार्तिकं। नाम तत्र समाचयनार्थे सम्भाण्डयते इति कथयति। पश्यन्तु, तत्र कथयति भाण्डानि समाचिनोति, राशीकरोति इत्यर्थः। अर्थात् एकत्रीकरोति इति भावः। तेषां सङ्कलनं, सञ्चयं करोति इत्यर्थः। भाण्डानां, भाण्डानि नाम पात्राणि। तत्र भाण्डशब्दात् णि सति भाण्डि इति प्रकृते धातुः सिद्धो भवति। ततः भाण्डि इत्येतस्य सम् उपसर्गः अपि अत्र स्वीक्रियते। लटि त गुणे अयादेशे तत्र सम्भाण्डयते इति रूपं भवति। सम्यक्। मूले लङः रूपं प्रदत्तं वर्तते। व्याख्याता अपि तत्र विशेषं कथयन्नस्ति। लङः न लुङः, तत् तदा एव कथयिष्यामः। आदौ रूपाणि वदामः क्रमशः। लटि सम्भाण्डयते, सम्भाण्डयेते, सम्भाण्डयन्ते, सम्भाण्डयसे, सम्भाण्डयेथे, सम्भाण्डयध्वे, सम्भाण्डये, सम्भाण्डयावहे, सम्भाण्डयामहे। ततः क्रीलिटि सम्भाण्डयाञ्चक्रे, सम्भाण्डयाञ्चक्राते, सम्भाण्डयाञ्चक्रिरे, सम्भाण्डयाञ्चक्रिषे, सम्भाण्डयाञ्चक्राथे, सम्भाण्डयाञ्चक्रिढ्वे, सम्भाण्डयाञ्चक्रे, सम्भाण्डयाञ्चक्रिवहे, सम्भाण्डयाञ्चक्रिमहे। बहुलिटि सम्भाण्डयां बभूव, सम्भाण्डयां बभूवतुः, सम्भाण्डयां बभूवुः, सम्भाण्डयां बभूविथ, सम्भाण्डयां बभूवथुः, सम्भाण्डयां बभूव, सम्भाण्डयां बभूव, सम्भाण्डयां बभूविव, सम्भाण्डयां बभूविम। असिलिटि सम्भाण्डयामास, सम्भाण्डयामासतुः, सम्भाण्डयामासुः, सम्भाण्डयामासिथ, सम्भाण्डयामासथुः, सम्भाण्डयामास, सम्भाण्डयामास, सम्भाण्डयामासिव, सम्भाण्डयामासिम। लुटि सम्भाण्डयिता, सम्भाण्डयितारौ, सम्भाण्डयितारः, सम्भाण्डयितासे, सम्भाण्डयितासाथे, सम्भाण्डयिताद्वे, सम्भाण्डयिताहे, सम्भाण्डयितास्वहे, सम्भाण्डयितास्महे। लृटि सम्भाण्डयिष्यते, सम्भाण्डयिष्येते, सम्भाण्डयिष्यन्ते, सम्भाण्डयिष्यसे, सम्भाण्डयिष्यसे, सम्भाण्डयिष्येथे, सम्भाण्डयिष्यद्वे, सम्भाण्डयिष्ये, सम्भाण्डयिष्यावहे, सम्भाण्डयिष्यामहे। लोटि सम्भाण्डयतां, सम्भाण्डयेतां, सम्भाण्डयन्तां, सम्भाण्डयस्व, सम्भाण्डयेथां, सम्भाण्डयध्वं, सम्भाण्डये, सम्भाण्डयै, सम्भाण्डयावहै, सम्भाण्डयामहै। लङि समभाण्डयता, समभाण्डयतां, समभाण्डयन्ता, समभाण्डयेतां, समभाण्डयन्ता। मध्यमपुरुष समभाण्डयथाः, समभाण्डयेथां, समभाण्डयध्वं, समभाण्डये, समभाण्डयावहि, समभाण्डयामहि। विधिलिङि सम्भाण्डयेता, सम्भाण्डयेतां, सम्भाण्डयेयातां, सम्भाण्डयेरन्, सम्भाण्डयेथाः, सम्भाण्डयेयाथां, सम्भाण्डयेध्वं, सम्भाण्डयेय, सम्भाण्डयेवहि, सम्भाण्डयेमहि। लुङि सम्भाण्डयीषीष्ठ, सम्भाण्डयीषीयास्तां, सम्भाण्डयीषीरन्, सम्भाण्डयीषीष्ठाः, सम्भाण्डयीषीयास्थां, सम्भाण्डयीषीढ्वं, सम्भाण्डयीषीय, सम्भाण्डयीषीवहि, सम्भाण्डयीषीमहि। लुङि समभाण्डता इति मूले उक्तमस्ति खलु। समबभाण्डता इति व्याख्याता कथयति। उपसर्गसमानाकारकं पूर्वपदं धातुसंज्ञाप्रयोजके प्रत्यये चिकीर्षिते पृथक् क्रियते इत्युक्तत्वात् सम्भाण्डशब्दात् क्यङपि भाण्डशब्दात् प्रागेव अडिति भावः।
क्यङि अपि इति कथयति। क्यङः तु प्रसङ्गः नास्ति खलु वयम् अग्रे एवम् उदपुपुच्छत इत्यादावपि तत्तु अस्माभिः उक्तं, परन्तु प्रकृते क्यङि अपि, तर्हि अपि न अत्र निचग्राह्यो वा? तथा न भवेत् खलु। णिङ्यपि इति अहं चिन्तयामि। इति वक्तव्यम्। अस्तु, अन्या प्रक्रिया पूर्ववदेव भवति। रूपाणि वदामः। समबभाण्डता समबभाण्डेता एवं समबभाण्डेतां समबभाण्डन्त समबभाण्डथाः समबभाण्डेथां समबभाण्डन्त समबभाण्डे समबभाण्डावहि समबभाण्डामहि। लृङि समभाण्डयिष्यत समभाण्डयिष्येतां समभाण्डयिष्यन्त समभाण्डयिष्यथाः समभाण्डयिष्येथां समभाण्डयिष्यध्वं समभाण्डयिष्ये समभाण्डयिष्यावहि समभाण्डयिष्यामहि। इमानि अत्र रूपाणि भवन्ति। ततः अग्रे किं कथयति? अग्रे वार्तिकमस्ति। यतोहि इतोपि पुच्छभाण्डचीवराणि, चीवर इति शब्दोपि अस्ति खलु अवशिष्टः। अतः तस्मात् णिङ् कस्मिन् अर्थे इति चेत् तत्र तत्र वार्तिकमस्ति मूले। चीवरादार्जने परिधाने च चीवरादर्जने परिधाने च अस्मात् णिङ् प्रत्ययः अर्जनार्थे परिधानार्थे च भवति इति भावः। व्याख्याता इत्यपि वार्तिकम्। एवं खलु मूले सञ्चीवरयते भिक्षुः, चीवराण्यर्जयति नाम वस्त्राणि अर्जयति, परिधत्ते वेत्यर्थः तेषां परिधापनं नाम परिधानं नाम तद् परिधापनं नाम तद् धरति धारयते इत्यर्थः। अत्रापि तदेव उपसर्गसमानकारकम् इत्यादि नियमः लङादिषु अवगन्तव्यः यत्र यत्र अटः प्रसङ्गः वर्तते। रूपाणि तत्र मूले रूपं सञ्जीवरयते इति दत्तमस्ति खलु। अस्तु अस्तु, रूपाणि वदामः। तत्र लटि सञ्जीवरयते सञ्जीवरयेते सञ्जीवरयन्ते सञ्जीवरयसे सञ्जीवरयेथे सञ्जीवरयध्वे सञ्जीवरये सञ्जीवरयावहे सञ्जीवरयामहे। लिटि तत्रापि क्रीलिटि सञ्जीवरयाञ्चक्रे सञ्जीवरयाञ्चक्राते सञ्जीवरयाञ्चक्रिरे सञ्जीवरयाञ्चक्रिषे सञ्जीवरयाञ्चक्राथे सञ्जीवरयाञ्चक्रिड्वे सञ्जीवरयाञ्चक्रे सञ्जीवरयाञ्चक्रिवहे सञ्जीवरयाञ्चक्रिमहे। भुविलिटि सञ्जीवरयां बभूव सञ्जीवरयां बभूवतुः सञ्जीवरयां बभूवुः सञ्जीवरयां बभूविथ सञ्जीवरयां बभूवथुः सञ्जीवरयां बभूव सञ्जीवरयां बभूव सञ्जीवरयां बभूविव सञ्जीवरयां बभूविम। असिलिटि सञ्जीवरयामास सञ्जीवरयामासतुः सञ्जीवरयामासुः सञ्जीवरयामासिथ सञ्जीवरयामासथुः सञ्जीवरयामास सञ्जीवरयामास सञ्जीवरयामासिव सञ्जीवरयामासिम। लुटि सञ्जीवरयिता सञ्जीवरयितारौ सञ्जीवरयितारः सञ्जीवरयितासि सञ्जीवरयितासे सञ्जीवरयितासाथे सञ्जीवरयिताध्वे सञ्जीवरयिताहे सञ्जीवरयितास्वहे सञ्जीवरयितास्महे। लृडि सञ्जीवरयिष्यते सञ्जीवरयिष्येते सञ्जीवरयिष्यन्ते सञ्जीवरयिष्यसे सञ्जीवरयिष्येथे सञ्जीवरयिष्यध्वे सञ्जीवरयिष्ये सञ्जीवरयिष्यावहे सञ्जीवरयिष्यामहे। लोटि सञ्जीवरयतां सञ्जीवरयेतां सञ्जीवरयन्तां सञ्जीवरयस्व सञ्जीवरयेथां सञ्जीवरयध्वं सञ्जीवरयै सञ्जीवरयाव
सञ्जीवरयावहै सञ्जीवरयामहै। लङि समजीवरयता समजीवरयेतां समजीवरयन्ता समजीवरयथाः समजीवरयेथां समजीवरयध्वं समजीवरये समजीवरयावहि समजीवरयामहि। विधिलिङ्गि सञ्जीवरयेता सञ्जीवरयेयातां सञ्जीवरयेरन् सञ्जीवरयेथाः सञ्जीवरयेयाथां सञ्जीवरयेध्वं सञ्जीवरयेया सञ्जीवरयेवहि सञ्जीवरयेमहि। आशीर्लिङ्गि सञ्जीवरयिषीष्ट सञ्जीवरयिषीयास्तां सञ्जीवरयिषीरन् सञ्जीवरयिषीष्ठाः सञ्जीवरयिषीयास्तां सञ्जीवरयिषीध्वं सञ्जीवरयिषीय सञ्जीवरयिषीवहि सञ्जीवरयिषीमहि। लुङि समचिजीवरता कथं द्वित्वादिकं कृत्वा सर्वं समचिजीवरता समचिजीवरेतां समचिजीवरन्त समचिजीवरथाः समचिजीवरेथां समचिजीवरध्वं समचिजीवरे समचिजीवरावहि समचिजीवरामहि। एवं खलु। लृङ्लकारे समजीवरयिष्यत समजीवरयिष्येतां समजीवरयिष्यन्त समजीवरयिष्यथाः समजीवरयिष्येथां समजीवरयिष्यध्वं समजीवरयिष्ये समजीवरयिष्यावहे वहि समजीवरयिष्यामहि। समीचीनम्। इमानि अत्र रूपाणि भवन्ति। अधुना तत्र अग्रिमं सूत्रम् आरभ्यते अथवा आरभते ग्रन्थकारः। व्याख्याता इङ्गितं करोति। मुण्डमिश्र इति मूले सूत्रं पठामः। मुण्डमिश्रश्लक्षणलवणव्रतवस्त्रहलकलकृततूस्तेभ्यो णिच् इत्यस्ति। एवं खलु। तत्र पदपरिचयम् आदौ प्राप्नुमः। मुण्डमिश्रश्लक्षणलवणव्रतवस्त्रहलकलकृततूस्तेभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। प्रकृते तत्र मुण्डादीनां शब्दानाम् येषां समाहारः भवति। नाम मुण्डमिश्रश्लक्षणलवणव्रतवस्त्रहलकालकृततूस्ता एतेषां समाहारः भवति। क्रियर्थे इति मूले तत्र उक्तवान् खलु। क्रियर्थे नाम प्रकृते तदेव शब्दवैरकलहाभ्रकण्वमेकेभ्यः करणे इत्यतः करणे इत्यस्य अनुवर्तनं भवति इत्यपि द्रष्टव्यम्। तदनुवर्तनम् आदाय एव क्रियर्थे इति कथयति। अपि च कर्मणोरन्ततोभ्यः प्रचरति तत् कर्मणः इत्यपि सम्बध्येत। यतः मुण्डं करोति मुण्डयति मुण्डमिति कर्मभूतं लब्धं खलु। अथवा क्रियर्थे क्रियर्थस्य वा ग्रहणात् तत्र कर्मत्वं लभ्यते। मुण्डादीनाम् आक्षिप्यते क्रियर्थद्वारा कर्म एतेषां कर्मत्वं मुण्डादीनां। व्याख्याता कथयति शेषपूर्णमिदं शब्दवैरकलहाभ्रकण्वमेककरणे इत्यतः करणे इत्यनुवर्तयति भावः। अस्तु तर्हि क्रमशः रूपाणि वदामः। तत्र मुण्डं करोति मुण्डयति एवं खलु। तत्र अस्मिन् अर्थे प्रकृते तदेव मुण्ड इत्यस्मात् शब्दात् णिचि सति मुण्डी इति भवति। अस्य रूपाणि वदामः। अपि च अयं णिच् अस्ति अतः णिचश्च इत्यस्य उपस्थितिः भविष्यति। अतः उभयपदित्वम् अत्र विद्यमानानां शब्दानां भविष्यति इत्यपि स्मरन्तु। सम्यक्। लटिपरस्मैपदपक्षे आदौ वदामः। मुण्डयति मुण्डयतः मुण्डयन्ति मुण्डयसि मुण्डयथः मुण्डयथ मुण्डयामि मुण्डयावः मुण्डयामः। आत्मनेपदपक्षे मुण्डयते मुण्डयेते मुण्डयन्ते मुण्डयसे मुण्डयेथे मुण्डयध्वे मुण्डये मुण्डयावहे मुण्डयामहे। लिटि
परस्मैपदपक्षे मुण्डयाञ्चकार मुण्डयाञ्चक्रतुः मुण्डयाञ्चक्रुः मुण्डयाञ्चकृथ मुण्डयाञ्चक्रतुः मुण्डयाञ्चकार मध्यमपुरुषे बहुवचने मुण्डयाञ्चक्र उत्तमपुरुषे मुण्डयाञ्चकार मुण्डयाञ्चक्र मुण्डयाञ्चकृव मुण्डयाञ्चकृम। ततः भुविलिटि मुण्डयां बभूव मुण्डयां बभूवतुः मुण्डयां बभूवुः मुण्डयां बभूविथ मुण्डयां बभूवथुः मुण्डयां बभूव मुण्डयां बभूव मुण्डयां बभूविव मुण्डयां बभूविम। एवं खलु। असिलिटि मुण्डयामास मुण्डयामासतुः मुण्डयामासुः मुण्डयामासिथ मुण्डयामासतुः मुण्डयामास मुण्डयामास मुण्डयामासिव मुण्डयामासिम। सम्यक्। आत्मनेपदपक्षे मुण्डयाञ्चक्रे मुण्डयाञ्चक्राते मुण्डयाञ्चक्रिरे मुण्डयाञ्चकृषे मुण्डयाञ्चक्राथे मुण्डयाञ्चकृड्वे मुण्डयाञ्चक्रे मुण्डयाञ्चकृवहे मुण्डयाञ्चक्रिमहे। लुटि मुण्डयिता मुण्डयितारौ मुण्डयितारः मुण्डयितासे मुण्डयितासि मुण्डयितास्थः मुण्डयितास्थ मुण्डयितास्मि मुण्डयितास्वः मुण्डयितास्मः इति परस्मैपदपक्षे। आत्मनेपदपक्षे मुण्डयिता मुण्डयितारौ मुण्डयितारः मुण्डयितासे मुण्डयितासाथे मुण्डयिताद्वे मुण्डयिताहे मुण्डयितास्वहे मुण्डयितास्महे। ततः लृटि परस्मैपदपक्षे मुण्डयिष्यति मुण्डयिष्यतः मुण्डयिष्यन्ति मुण्डयिष्यसि मुण्डयिष्यत्थः मुण्डयिष्यथ मुण्डयिष्यामि मुण्डयिष्यावः मुण्डयिष्यामः। आत्मनेपदपक्षे मुण्डयिष्यते मुण्डयिष्येते मुण्डयिष्यन्ते मुण्डयिष्यसे मुण्डयिष्येथे मुण्डयिष्यद्वे मुण्डयिष्ये मुण्डयिष्यावहे मुण्डयिष्यामहे। ततः लोटि परस्मैपदपक्षे मुण्डयतु मुण्डयतात् मुण्डयतां मुण्डयन्तु मुण्डय मुण्डयतात् मुण्डयतं मुण्डयत मुण्डयानि मुण्डयाव मुण्डयाम। आत्मनेपदपक्षे मुण्डयतां मुण्डयेतां मुण्डयन्तां मुण्डयस्व मुण्डयेथां मुण्डयध्वं मुण्डयै मुण्डयावहै मुण्डयामहै। लङि परस्मैपदपक्षे अमुण्डयत् अमुण्डयताम् अमुण्डयन् अमुण्डयः अमुण्डयतम् अमुण्डयत अमुण्डयम् अमुण्डयाव अमुण्डयाम। आत्मनेपदपक्षे अमुण्डयत अमुण्डयेताम् अमुण्डयन्त अमुण्डयधाः अमुण्डयेथाम् अमुण्डयध्वम् अमुण्डये अमुण्डयावहि अमुण्डयामहि। विधिलिङि परस्मैपदपक्षे मुण्डयेत् मुण्डयेतां मुण्डयेयुः मुण्डयेः मुण्डयेतं मुण्डयेत मुण्डयेयं मुण्डयेव मुण्डयेम। आत्मनेपदपक्षे मुण्डयेता मुण्डयेयातां मुण्डयेरन् मुण्डयेथाः मुण्डयेयाथां मुण्डयेध्वं मुण्डयेय मुण्डयेवहि मुण्डयेमहि। आशीलिङि परस्मैपदपक्षे मुण्ड्यात् मुण्ड्यास्तां मुण्ड्यासुः मुण्ड्याः मुण्ड्यास्तं मुण्ड्यास्त मुण्ड्यासं मुण्ड्यास्व मुण्ड्यास्म। आत्मनेपदपक्षे मुण्डयीषीष्ट मुण्डयीषीयास्तां मुण्डयीषीरन् मुण्डयीषीष्ठाः मुण्डयीषीयास्तां मुण्डयीषीढ्वं मुण्डयीषीय मुण्डयीषीवहि मुण्डयीषीमहि। लुङि परस्मैपदपक्षे अमुमुण्डत् अमुमुण्डताम् अमुमुण्डन् अमुमुण्डः अमुमुण्डतम् अमुमुण्डत अमुमुण्डम् अमुमुण्डाव अमुमुण्डाम। आत्मनेपदपक्षे अमुमुण्डत अमुमुण्डेताम् अमुमुण्डन्त अमुमुण्डथाः अमुमुण्डेथाम् अमुमुण्डध्वम् अमुमुण्डे अमुमुण्डावहि अमुमुण्डामहि। लृङि परस्मैपदपक्षे अमुण्डयिष्यत् अमुण्डयिष्यताम् अमुण्डयिष्यन् अमुण्डयिष्यः अमुण्डयिष्यतम् अमुण्डयिष्यत अमुण्डयिष्यम् अमुण्डयिष्याव अमुण्डयिष्याम। आत्मनेपदपक्षे अमुण्डयिष्यत अमुण्डयिष्येताम् अमुण्डयिष्यन्त अमुण्डयिष्यथाः अमुण्डयिष्येथाम् अमुण्डयिष्यध्वम् अमुण्डयिष्ये अमुण्डयिष्यावहि अमुण्डयिष्यामहि। समीचीनम्। ततः अग्रे यद्यपि मूले तावत् वार्तिकं व्रतशब्दविषये उच्यमानं वर्तते, ततः पूर्वम् अन्येपि केचन शब्दाः ये सूत्रे वर्तन्ते तेषामपि रूपाणि कथयामः। मिश्रशब्दः अग्रिमः वर्तते। तत्र मिश्रं करोति इत्येतस्मिन् अर्थे, यतोहि क्रियर्थः इत्युच्यमानः अस्ति खलु, मिश्रयति इति रूपं स्यात्। मिश्री इति अत्र णिजन्तः यन्धातुः भवति, णिचश्च इति कारणात् उभयपदित्वमत्र भवति। अतः लटि परस्मैपदपक्षे आदौ रूपाणि वदामः। मिश्रयति मिश्रयतः मिश्रयन्ति, मिश्रयसि मिश्रयत्थः मिश्रयथ मिश्रयामि मिश्रयावः मिश्रयामः। आत्मनेपदपक्षे
मिश्रयते मिश्रयेते मिश्रयन्ते मिश्रयसे मिश्रयेथे मिश्रयित्वे मिश्रये मिश्रयावहे मिश्रयामहे। लिटि परस्मैपदपक्षे मिश्रयाञ्चकार मिश्रयाञ्चक्रतुः मिश्रयाञ्चक्रुः मिश्रयाञ्चकर्थ मिश्रयाञ्चक्रतुः मिश्रयाञ्चक्र मिश्रयाञ्चकार मिश्रयाञ्चकृब मिश्रयाञ्चकर मिश्रयाञ्चकृब मिश्रयाञ्चकृम। भुवि लिटि मिश्रयां बभूव मिश्रयां बभूवतुः मिश्रयां बभूवुः मिश्रयां बभूविथ मिश्रयां बभूवथुः मिश्रयां बभूव मिश्रयां बभूव मिश्रयां बभूविव मिश्रयां बभूविम। असिलिटि मिश्रयामास मिश्रयामासतुः मिश्रयामासुः मिश्रयामासिथ मिश्रयामासथुः मिश्रयामास मिश्रयामास मिश्रयामासिव मिश्रयामासिम। आत्मनेपदपक्षे मिश्रयाञ्चक्रे मिश्रयाञ्चक्राते मिश्रयाञ्चक्रिरे मिश्रयाञ्चकृषे मिश्रयाञ्चक्राथे मिश्रयाञ्चकृष्वे मिश्रयाञ्चक्रे मिश्रयाञ्चकृवहे मिश्रयाञ्चकृमहे। ततः अग्रे लुटि परस्मैपदपक्षे मिश्रयिता मिश्रयितारौ मिश्रयितारः मिश्रयितासि मिश्रयितास्थः मिश्रयितास्थ मिश्रयितास्मि मिश्रयितास्वः मिश्रयितास्मः। आत्मनेपदपक्षे मिश्रयिता मिश्रयितारौ मिश्रयितारः मिश्रयितासे मिश्रयितासाथे मिश्रयिताद्वे मिश्रयिताहे मिश्रयितास्वहे मिश्रयितास्महे। लृटि परस्मैपदपक्षे मिश्रयिष्यति मिश्रयिष्यतः मिश्रयिष्यन्ति मिश्रयिष्यसि मिश्रयिष्यत्थः मिश्रयिष्यथ मिश्रयिष्यामि मिश्रयिष्यावः मिश्रयिष्यामः। आत्मनेपदपक्षे मिश्रयिष्यते मिश्रयिष्येते मिश्रयिष्यन्ते मिश्रयिष्यसे मिश्रयिष्येथे मिश्रयिष्यद्वे मिश्रयिष्ये मिश्रयिष्यावहे मिश्रयिष्यामहे। लोटि परस्मैपदपक्षे मिश्रयतु मिश्रयतात् मिश्रयतां मिश्रयन्तु मिश्रय मिश्रयतात् मिश्रयतं मिश्रयत मिश्रयाणि मिश्रयाव मिश्रयाम। आत्मनेपदपक्षे मिश्रयतां मिश्रयेतां मिश्रयन्तां मिश्रयस्व मिश्रयेथां मिश्रयध्वं मिश्रयै मिश्रयावहै मिश्रयामहै। लङि परस्मैपदपक्षे अमिश्रयत् अमिश्रयताम् अमिश्रयन् अमिश्रयः अमिश्रयतम् अमिश्रयत अमिश्रयम् अमिश्रयाव अमिश्रयाम। आत्मनेपदपक्षे अमिश्रयता अमिश्रयेताम् अमिश्रयन्त अमिश्रयथाः अमिश्रयेथाम् अमिश्रयध्वम् अमिश्रये अमिश्रयावहि अमिश्रयामहि। विधिनि परस्मैपदपक्षे मिश्रयेत् मिश्रयेतां मिश्रयेयुः मिश्रयेः मिश्रयेतं मिश्रयेत मिश्रयेयं मिश्रयेव मिश्रयेम। आत्मनेपदपक्षे मिश्रयेत मिश्रयेयातां मिश्रयेरन् मिश्रयेथाः मिश्रयेयाथां मिश्रयेध्वं मिश्रयेय मिश्रयेवहि मिश्रयेमहि। आशीलिङ्गि परस्मैपदपक्षे मिश्रयात् मिश्रयास्तां मिश्रयासुः मिश्रयाः मिश्रयास्तं मिश्रयास्त मिश्रयासं मिश्रयास्व मिश्रयास्म। आत्मनेपदपक्षे मिश्रयीषीष्ठ मिश्रयीषीयास्तां मिश्रयीषीरन् मिश्रयीषीष्ठाः मिश्रयीषीयास्थां मिश्रयीषीढ्वं मिश्रयीषीय मिश्रयीषीवहि मिश्रयीषीमहि। लुङि परस्मैपदपक्षे अमिमिश्रत् अमिमिश्रताम् अमिमिश्रन् अमिमिश्रः अमिमिश्रतम् अमिमिश्रत अमिमिश्रम् अमिमिश्राव अमिमिश्राम। आत्मनेपदपक्षे अमिमिश्रता अमिमिश्रेताम् अमिमिश्रन्त अमिमिश्रथाः अमिमिश्रेथाम् अमिमिश्रध्वम् अमिमिश्रे अमिमिश्रावहि अमिमिश्रामहि। लृङि परस्मैपदपक्षे अमिश्रयिष्यत् अमिश्रयिष्येताम् अमिश्रयिष्यताम् अमिश्रयिष्यन् अमिश्रयिष्यः अमिश्रयिष्यतम् अमिश्रयिष्यत अमिश्रयिष्यम् अमिश्रयिष्याव अमिश्रयिष्याम इति अत्र रूपाणि भवन्ति। श्लक्षणं करोति श्लक्षणयति इत्यादीनि रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तौष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते नामधातुप्रकरणस्यास्य
अस्माकं क्रमे अयं 15 पाठः सम्पन्नतां गतः। अग्रिमं पाठम् आदाय उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।